नाम किंचित ज्ञानमेव तु ध्यायते। व्यङ्ग्येषु तस्य वाक्येली वाक्येली की जाता है वो अथ अधिबलं जातः यत्र भीमस्य पुनश्च दुर्योधनस्य श्लोकौ आस्तां परस्परं स्वकीयां प्रशंसां कुरुतः यत् अहम् अधिकः श्रेष्ठः अस्मि तर्हि अत्र अधिबलम् इति अस्तु। अग्रे अस्ति गण्डः। प्रस्तुत संबंधिभिर्नानार्थं सहशोधितम्। गण्डः इति विध्यङ्गं कीदृशं भवति तद्विषये उक्तमस्ति यत् प्रस्तुत संबंधिभिन्नार्थं सहशोधितम्। अरे बाबू टीवी बंद कर तो रे। भवान म्यूट करो तो। हर्ष टीवी बंद करो बेटा। सुनील महोदय भवान म्यूट करो तो। तत्र अत्र अस्ति किं यत् प्रस्तुत संबंधि भिन्नार्थं सहसा उदितम् यत् एकं किमपि चलति तस्मिन्नेव समये द्वितीयम् अकस्मात् आगच्छति यत् वक्तव्यमस्ति तस्मिन्नेव वक्तव्ये किञ्चित् अंशं गृहीत्वा अपरस्य आगन्तुकस्य अर्थस्य प्रतीतिः यदा भवति तदा गण्डः इति। अहं वारं अच्छा भवतु अस्य उदाहरणं पूर्वं कथयामि। उत्तररामचरिते अस्ति रामः कथयति बहु प्रसिद्धः श्लोकः अस्ति इयं गेहे लक्ष्मीः इयम् अमृतवर्तिर्नयनयोः रसावस्या स्पर्शो वपुषि वहलश्चन्दनरसः अये बाहुकण्ठे शिशिरमसृणो मौक्तिकसरः किमस्या न प्रेयो यदि परमसह्यस्तु विरहः। रामः यः अस्ति स्वकीयायाः पत्न्याः सीतायाः विषये कथयति यत् एषा सीता मदीया कीदृशी अस्ति सर्वदैव एषा मया सह संयुक्ता भवति परन्तु अन्तिमे चरणे सः कथयति अस्य श्लोकस्य शब्दशः अर्थं न करोमि यतोहि एषः तु बहु प्रसिद्धः श्लोकः अस्ति। अब वस्तुतः अन्ते यत् चरणमस्ति तत् चरणमेव महत्वपूर्णमस्ति। सः कथयति तर्हि एतादृशी मम पत्नी सीता मया सह इत्थं संयुक्ता अस्ति यत् सर्वदैव प्रतीयते यत् द्वयोः मध्ये कोऽपि भेदः नास्ति इति। परन्तु किमस्याः न प्रेयो यदि परमसह्यस्तु विरहः। यदि तया सह विरहः भविष्यति तर्हि कथं सः विरहः सह्यः भविष्यति। तस्य विरहस्य सहनं तु कर्तुं शक्यते एव नहि। तस्मिन्नेव समये प्रतिहारी आगत्य प्रविश्य कथयति देव उपस्थितः। सः कथयति रामः किमस्या न प्रेयो यदि परमसह्यस्तु विरहः। विरहः यदि आगमिष्यति सः मत्कृते सह्यः न भविष्यति
तस्मिन्नेव समये प्रतिहारी आगत्य कथयति देव उपस्थितः। अत्र वाक्ये यदस्ति यत् तादृशः वीरः मत्कृते सह्यः न भविष्यति तस्मिन्नेव समये प्रतिहारी आगत्य कथयति देव उपस्थितः। रामः पृच्छति आर्य कः उपस्थितः? प्रतिहारी कथयति देवस्यासन्न परिचारको दुर्मुखः। भवतः अतीव निकटस्थः यः सेवकः अस्ति दुर्मुखः सः उपस्थितः अस्ति। परन्तु प्रतिहार्याः यत् वाक्यमस्ति तस्मिन् वाक्ये इत्थं प्रतीयते यत् वीरः एव उपस्थितः अस्ति। तर्हि वीरस्य उपस्थितिः जाता इति अनेन ध्वन्यते। तर्हि इत्थम् अत्र गण्डः अस्ति। अर्थात् किमपि कश्चित् प्रसङ्गः भिन्नः अस्ति तस्मिन् प्रसङ्गे यत् उच्यते तेनैव वाक्येन सह अन्वयं कृत्वा यदि कोऽपि अन्यः अर्थः आगच्छति अन्यत् वाक्यम् आगच्छति तदा तत्र गण्डः भवति। सः कथयति यत् सीतायाः विरहः तु मत्कृते असह्यः भविष्यति तस्मिन्नेव समये प्रतिहारी आगत्य कथयति देवः उपस्थितः। अर्थात विरह उपस्थितः ऐसा अर्थ प्रतीयते। इत्थम् अत्र गण्डः अस्ति। वस्तुतः मया बहुवारं तस्मिन् विषये विचारः कृतः अस्ति यत् गण्डः अस्ति। पुनश्च पताकास्थानकस्यापि अस्माभिः परिभाषा दृष्टा अस्ति। यत्रार्थे चिन्तिते अन्यस्मिन् अन्योर्थः प्रतीयते सा तत्पताकास्थानकं भवति। तत्रापि तु एतादृशी स्थितिः एव भवति। तर्हि द्वयोः मध्ये कः भेदः? मया बहुवारं विचारः कृतः अस्ति। अधुना पर्यन्तं तस्य पूर्णतया समाधानं मम मनसि कदापि न जातमस्ति। तथैव गण्डः अपि पताकास्थानकवत् एव अस्ति अथवा पताकास्थानकं तु गण्डवदेव अस्ति इति वक्तुम् अहं पारयामि। मम मनसि एषः भावः आगच्छति। भवतु नाम इत्थं गण्डः अस्ति यत् किमपि वाक्यम् आगच्छति तस्मिन् वाक्ये कोऽपि एतादृशः अंशः आगच्छति यः भिन्नतया उक्तः अस्ति परन्तु तस्मिन्नेव समये कोऽपि अन्यः आगत्य यत् वाक्यं पठति कथयति तेन वाक्येन तस्य सम्बन्धः जायते। तर्हि भिन्नः अर्थः अत्र आगच्छति तदा गण्डः इति भवतु। तर्हि इत्थम् अत्र गण्डः इति। अत्र रामजी उपाध्यायेन विस्तरेण एतस्मिन् विषये विचारः कृतः अस्ति। सः लिखते गण्ड की परिभाषा में भरत ने 4 आवश्यक तत्व बताए हैं। संरंभ तथा संभ्रम, विवाद, अपवाद और अनेक अर्थों का संकेत। अनेन प्रकारेण भारतस्य नाट्यशास्त्रे गण्ड विषये विस्तरेण विवेचनं कृतमस्ति। गण्ड में पहले से चले आते हुए प्रकरण के प्रायः अपने आप पूर्ण वाक्य या शब्द का प्रकरण के बाहर से सहसा प्रस्तुत वाक्य का शब्द से संश्लेष इस प्रकार कर दिया जाता है कि प्रथम वक्ता के लिए अनभिष्ट अर्थ झलकने लगता है। तर्हि रामस्य कृते अभिष्टः अर्थः नास्ति परन्तु अनभिष्टार्थः अत्र आगच्छति। अतएव अत्र गण्डः।
यह भावी अनिष्ट का सूचक होता है। गंड का अर्थ फोड़ा होता है, स्फोट। अत्र संस्कृते एकं वाक्यम् आगच्छति, अयम् अपरो गण्डस्योपरि स्फोटः। पूर्वमेव रोगः आसीत्, अधुना गण्डस्योपरि एकः स्फोटः अपि आगतः। तर्हि गण्डः इत्यस्यापि अभिप्रायः स्फोटः एव भवति। फोड़ा, नाट्य प्रकरण में यह फोड़े की भांति दूषित और दुखदायी भावी घटना का संकेत करता है। भवतु तर्हि अनेन प्रतीयते यत् गण्डे किं भवति, दुःखात्मकम् एव किमपि भवति, परन्तु पताकास्थानकायां दुःखात्मकं न भवति। तत्र तु अग्रे किञ्चित् भविष्यति, तस्य सूचना पूर्वम् आगच्छति, सा सूचना सुखकरी एव भवति इति पताकास्थानके भवति। गण्डे अपि तथैव अस्ति। अत्रापि विरहः असह्यः इति यथा चिन्तयति रामः, सः एव विषयः तु अग्रे गत्वा भवति। सीतायाः निर्वासनं भवति, पुनः सीतया सह विरहः तु जायते एव, परन्तु अत्र दुःखम् अस्ति। अपताकास्थानकेषु सुखं भवति इति वक्तुं शक्यते। अस्तु, अधुना अवस्यन्दितम् अग्रिमं विध्यङ्गमस्ति, अवस्यन्दितम् इति। यथोक्तस्यान्यथा व्याख्या यत्र अवस्यन्दितम् तत्। यथोक्तस्य अन्यथा व्याख्या किंचित उच्यते, तस्य भिन्नः कोऽपि अर्थः स्वीक्रियते। कथ्यते किंचित, तस्य अर्थः किंचित भिन्नः एव स्वीक्रियते। तदा इत्थं यत् अंगं भवति तत् अवस्यन्दितम् इति। यथा छलित रामायणे सीता कथयति, जात कल्यं खलु युवाभ्याम् अयोध्यायां गन्तव्यम्, तत्र स राजा विनयेन नमितव्यः। कल्यं खलु, अत्र कल्य शब्दस्य उल्लेखः अस्ति, तस्य अभिप्रायः अस्ति श्वः युवाभ्याम अर्थात लवकुशाभ्याम अयोध्यायां गन्तव्यम्। अयोध्या नगरे द्वावपि गमिष्यतः, तत्र स राजा विनयेन नमितव्यः। तत्र द्वावपि यह राजा भविष्यति भवति, अर्थात रामः यः अस्ति, तेन सह विनय पूर्वकं व्यवहारः करणीयः इति। अत्र कल्यम् इति यह शब्दः अस्ति, सः शब्दः श्वः इति अर्थात आने वाला कल, इस अर्थ को बोधित करने वाला है। इत्थं प्रतीयते यत् कल्य शब्दः प्राकृत भाषायाम् आसीत्, तेनैव साम्प्रतं हिंदी भाषायां कल इति शब्दः अस्ति। आगामी दिवसः यः अस्ति सः श्वः इति भवति। विगतः दिवसः किं कथ्यते? यः इत्यस्य कृते यास्केन निरुक्तिः दत्ता अस्ति। यः हीनः कालः यः इति यः, इत्थं यास्केन यः इत्यस्य निरुक्ति निर्वचनं दत्तमस्ति। अस्तु, हीनं गतं
गतः दिवसः तथैव यः। अस्तु, तर्हि कल्य शब्दः प्राकृत भाषायाम् अस्ति, तेनैव हिंदी भाषायां कल इति शब्दः आगतः अस्ति इति प्रतीयते। अस्तु, तर्हि सा कथयति यत् द्वावपि भवन्तौ भविष्यतः राज्ञः पार्श्वे तत्र विनयपूर्वकम् आचरणं करणीयम्। तदा लवः पृच्छति, अम्ब किम् आवाभ्यां राजोपजीविभ्यां भवितव्यम्? किं यथा राज्ञः पार्श्वे तस्य उपजीविनः, तस्य अनुचराः, सेवकाः आचरणं कुर्वन्ति, तथैव अस्माभिः अपि आचरणं करणीयं भविष्यति किम्? तदा सीता कथयति, जात स खलु युवयोः पिता। पुत्र, सः तु युवयोः भवतोः पिता अस्ति, परन्तु अधुना पर्यन्तं तु कदापि एषा वार्ता आगता एव नास्ति। लवकुशौ इत्थं न जानीतः स्म स्वः यत् आवयोः पिता रामः अस्ति इति, परन्तु सीतायाः मुखतः अकस्मात् वाक्यमागतं यत् सः खलु युवयोः पिता अस्ति। तदा लवः पृच्छति पुनः, किम् आवयोः रघुपति पिता? किं रामचन्द्रः आवयोः पिता अस्ति? सीता साशंकम्, अधुना विभ्रमपूर्वकं सा चिन्तयति यत् मम मुखात् इदं किम् आगतम्। यद्यपि इदमेव सत्यमस्ति, परन्तु अधुना पर्यन्तं लवकुशौ न जानीतः यत् द्वयोः पिता रामचन्द्रः अस्ति, परन्तु अकस्मात् अस्याः मुखतः आगतम् इदं वाक्यं। तदा अधुना आशंकायुक्तं सा कथयति, अरे जात न खलु परम युवयोः सकलाय एव पृथिव्याः सः पिता भवति। नहीं, एतादृशी वार्ता नास्ति। राजा तु सर्वेषां पिता मन्यते, अतएव भवतः अपि पिता भवेत् इत्यत्र कः? अतएव सा किञ्चित् वाक्ये परिवर्तनं विधाय कथयति यत् सः तु सर्वेषां ये प्रजावर्गे सन्ति तेषां सर्वेषां पिता रूपेण राजा भवति। रघुवंशे एकं वाक्यम् आगच्छति एतस्मिन् विषये, स पिता पितरस्तेषां केवलं जन्म हेतवः। रघु विषये तत्र वाक्यम् आगच्छति, स पिता, स एव सर्वेषां पिता रूपेण अस्ति। पिता कः भवति? यः पालनं करोति। अतएव राजा यः भवति सः पालनं करोति, अतएव पालनकर्ता रूपेण सः पिता भवति। तत्र अग्रे उक्तमस्ति, पितरस्तेषां केवलं जन्म हेतवः। वास्तविक रूपेण पितरौ यौ आस्तां तौ तु केवलं जन्म प्रदाता रूपेण आस्तां। वस्तुतः पिता तु राजा रघुः एव आसीत्। अतएव तत्रापि एषः एव विषयः उक्तः अस्ति। तथैव एषा शकुन्तला कथयति यत् नहीं, शकुन्तला न, तत्र तु एषा अस्ति, सीता अस्ति। सीता कथयति यत् सः
युवयोः एव केवलं न अपितु समग्रस्य प्रजावर्गस्य पिता रूपेण अस्ति, यतो हि सः राजा अस्ति। अस्तु, तर्हि इत्थं वार्ता या भिन्नरूपेण तस्य प्रतिपादनम्। तर्हि इत्थम् अवश्यमित्थम्। अधुना अग्रे नालिका। नालिका इति विध्यङ्गम्। सोपहासा निगूढार्था नालिकेव प्रहेलिका। प्रहेलिकावत् उपहासा निगूढार्था च। उपहासा उपहास पूर्वकम अर्थात हास्योत्पादकम वाक्यम प्रहेलिकावत् भवति। प्रहेलिकावत् भवति। अयत्र निगूढ कोऽपि अर्थः, रहस्यात्मकः कोऽपि अर्थः तत्र आगच्छति, तदा विध्यङ्गं नालिका इति कथ्यते। नालिका विध्यङ्गे किं भवति? यत् हास्यपूर्वकं रहस्यात्मकं वाक्यं भवति, तत् वाक्यं प्रहेलिकावत् भवति। यथा मुद्राराक्षस नाटके। अयम् अंशः मुद्राराक्षसस्य प्रथमे अंके एव आगच्छति। प्रथमे अंके अस्ति अथवा द्वितीये अंके? द्वितीये अंके, नाम स्मरति। भवत् चरः सेवकः यः अस्ति सः कथयति, हंहो ब्राह्मण मा कुप्य किमपि तवोपाध्यायो जानाति किमप्यस्मादृशाः जनाः जानन्ति। वस्तुतः सिद्धार्थकः अस्ति, नहीं सारङ्गवः अस्ति, नहीं सिद्धार्थकः एव। सिद्धार्थकः अस्ति चाणक्यस्य शिष्यः। सः तं प्रति कोऽपि अन्यः यः आगतः अस्ति सः कथयति यत् ओ ब्राह्मण मा कुप्य क्रोधं मा कुरु किमपि तव उपाध्यायो जानाति किंचित तत्त्वं किंचित रहस्यं तव उपाध्यायः अर्थात् चाणक्यः जानाति किमप्यस्मादृशाः जनाः जानन्ति। किंचित इत्थम् अपि अस्ति यत् अस्मादृशाः ये जनाः सामान्याः जनाः भवन्ति ते जानन्ति। तदा शिष्यः इदं वाक्यं श्रुत्वा अतीव क्रोधितो भवति। किमस्मात् उपाध्यायस्य सर्वज्ञत्वम् अपहर्तुम् इच्छसि? भवान् कथयति यत् किंचित रहस्यात्मकं विषयं तव उपाध्यायः जानाति अर्थात् चाणक्यः जानाति, किंचित मादृशः जनः अपि जानाति। तर्हि कथयति यत् किं कथयसि? अरे मम गुरु यः उपाध्यायः अस्ति चाणक्यः सः तु सर्वज्ञवत् अस्ति। तर्हि सर्वज्ञत्वं तस्य चोरयितुम् इच्छति। सः तु सर्वज्ञः अस्ति, सः किं न जानाति? तर्हि अत्र प्रहेलिकावत् वाक्यमस्ति, गूढरहस्यात्मकं किमपि वाक्यमस्ति, अत्र हास्यमपि उत्पद्यते। तदा पुनः चरः यः अस्ति आगतः यः अस्ति गुप्तचरः, सः कथयति यदि ते उपाध्यायः सर्वं जानाति तज्जानातु तावत् कस्य चन्द्रः न बिप्रेत इति। सः यः गुप्तचरः आगतः अस्ति सः कथयति यदि ते उपाध्यायः सर्वं जानाति, भवान् कथयति यत् मम आचार्यः सर्वज्ञः अस्ति, तर्हि यदि सः सर्वज्ञः अस्ति तर्हि
इदं जानाति यत् किं कस्य चन्द्रः न विप्रेत इति। के एतादृशाः जनाः सन्ति ये चन्द्रं न स्वीकुर्वन्ति। चन्द्रम् अर्थात् चन्द्रगुप्तम्। अत्र भावः अस्ति चन्द्रगुप्तं, परन्तु सः इत्थं वक्तुं न इच्छति, यतोहि अन्येपि शृण्वन्ति, अत एव चन्द्रगुप्त इति शब्दं सः न कथयति, केवलं चन्द्रम् इति शब्दं कथयति। के एतादृशाः जनाः सन्ति ये चन्द्रगुप्तं न इच्छन्ति। तर्हि इत्युपक्रमे चाणक्य चन्द्रगुप्तादपरक्तान् पुरुषान् जानामि इत्युक्तः भवति। तदा गृहे चाणक्य सर्वं शृणोति द्वयोः वार्तालापं। तदा सः चिन्तयति यत् निश्चयेन एषः मम कोऽपि गुप्तचरः भवेत्, यः इत्थं सूचयति यत् अनेके जनाः एतादृशाः सन्ति पाटलिपुत्रे ये चन्द्रगुप्तं न इच्छन्ति, चन्द्रगुप्तस्य विरोधिनः सन्ति इति। तर्हि इत्थम् एतदर्थं यत् वक्तव्यमस्ति, यः वार्तालापः अस्ति, सः वार्तालापः एतादृशः अस्ति यत्र प्रहेलिकावत् निगूढार्थः हास्यपूर्वकम् अस्ति, अत एव अत्र नालिका इति। प्रथमाङ्के एव अस्ति, प्रथमाङ्के एव अस्ति एषः अंशः। प्रथमाङ्के एव अष्टादश नवविंशतिः श्लोके। भवान् तु दृष्टवान् अपि। भवतु नाम तदनन्तरम् अन्यं विध्यङ्गम् अस्ति असत्प्रलापः। अत्र मम कार्यमस्ति, मम पुस्तकम् अत्रैव अस्ति, मुद्राक्षस परिशीलनम्। भवन्तः कथयन्ति भवतु शोभनं। विस्मरणं जायते। अधुना असत्प्रलापः। असम्बद्ध कथा प्राय सत्प्रलापो यथोत्तरम्। असम्बद्ध कथा प्रलाप प्राय असत्प्रलाप, परस्परम् असत्प्रलापः। प्रश्नः किञ्चित् अस्ति, उत्तरं किञ्चित् भिन्नतया दीयते, अथवा किञ्चित् उन्मत्तवत् किञ्चित् उच्यते। एतादृशं यत् वाक्यं भवति तत् भवति असत्प्रलापः इति। तथा अत्र अस्ति अत्र एकः श्लोकः आगच्छति। अर्चिस्मन्ति विदार्य वक्त्रकुहराण्यासिकतो वासुदे रङ्गुल्या विषकर्पूरान् गणयतः संस्पृश्य दन्तान् करान् एकं त्रीणि नवाष्टसप्तपदिति प्रध्वस्त संख्याक्रमा वाचः क्रौञ्चरिपो शिशित्व विकला श्रेयांस्युपुष्यन्तु वः। अत्र बालकस्य कुमारस्य शिशुरूपेण चित्रणमस्ति। यद्यपि कुमारः बालकः एव किं कृतवान्, सः शत्रुणः विनाशं कृतवान् आसीत्। बालकः अपि कुमारः, अत एव तस्य कुमार इति नाम एव जातमस्ति। कुमारः इति यदि वयं कथयामः तदा कुमारः इति कुमारकार्तिकेयः। इत्थं कुमारशब्देन कुमारकार्तिकेयस्यैव बोधः भवति। कुमारस्य अपरं नाम अस्ति स्कन्दः।
स्कन्दस्वात् तेनैव नाम्ना स्कन्दपुराणमस्ति। अय्यप्पा अपि कुमारः सन्ति खलु? दक्षिण भारते आसीत् अत एव जानाति। अन्यत् किमपि नाम? अन्यत् नाम कुमार कार्तिकेयस्य एकम् अपरं नाम बहु प्रसिद्धमस्ति, गुहः। गुहः गुहः अपि तस्य नाम अस्ति। तस्य अनेकानि नामानि सन्ति, इतः परमपि बहूनि नामानि स्युः। अस्तु, तर्हि सः शिशुः कुमारः कार्तिकेयः शिवस्य क्रोडे उपविष्टः अस्ति। तत्र शिवस्य गले वासुकीनागः अस्ति। तस्य वासुकीनागस्य मुखे दन्ताः सन्ति। तेषां दन्तानाम् एषः गणनां करोति, परन्तु शिशुः अस्ति, अधुना सम्यक् रूपेण न जानाति क्रमः। तर्हि कथयति 1 3 9 8 7 षट्, क्रमः भिन्नः। यतोहि सः सम्यक् रूपेण 1 2 3 4 5 6 7 इत्थं सः न जानाति। अतएव सः कथयति 1 3 9 8 7 षट्। तर्हि इत्थं यः कुमारः कार्तिकेयः अस्ति वदति, तादृशः कुमारः भवतां कल्याणं करोतु। इत्थम् अत्र श्लोकः अस्ति। अतएव असत् प्रलापः सम्यक् रूपेण क्रमः तत्र न विराजते, परन्तु तत्र कारणम् अस्ति यत् एषः शिशुः अस्ति। शिशुत्वेन तस्य एषः प्रयोगः यः अस्ति सः असत् प्रलापः अस्ति, परन्तु असत् प्रलापः तु नास्ति एव। यतोहि तत्र बाल्यावस्था तस्य अस्ति। अस्तु, पश्यामः इदं श्लोकम्। अर्चिस्मन्ति विदार्य वक्त्रकुहराण्यासृक्कतो वासुके अंगुल्यात् विषकर्पूरान् गणयतः संस्पृश्य दन्तान् पुरान्। दन्तान् करान् अत्र दन्तान् पुरान् भवेत्। एषः यः कुमारः कार्तिकेयः अस्ति सः किं करोति? वासुके, सः वासुकी कीदृक् अस्ति? सृक्कतः, सृक् अर्थात् माला रूपेण शिवस्य गले अस्ति। सः कीदृशः? अर्चिस्मन्ति विदार्य वक्त्रकुहरान्। वक्त्रकुहरान्, वक्त्रं मुखं, मुखकुहरतः अर्चिस्मन्ति अर्थात् शोभायमानान्। तत्र दन्तपङ्क्तिः या अस्ति सा दन्तपङ्क्तिः शोभायमाना अस्ति। वासुके दन्तपङ्क्तिः शोभायमाना अस्ति। तां दन्तपङ्क्तिम् अंगुली माध्यमेन एकं इत्थं करोति। विषकर्पूरान् गणयत। वासुकिः अस्ति, वासुकी नागः अस्ति। तस्य मुखे दन्तेषु तु विषः तु भवेदेव। दन्तपङ्क्ति कर्पूरम् अस्ति। कर्पूरम् उत्खातिनी अस्ति, उबड़ खाबड़। तर्हि
खातिनी या दंत पंक्ति अस्ति तस्य संस्पृश्य दंतांकुरान् यः गणयति एकं त्रीणि नव अष्ट सप्त षट् इति प्रध्वस्त संख्याक्रमः भिन्नतया संख्याक्रमः यत्र विराजते वाचः क्रौञ्चरिपो शिशुत्व विकला श्रेयांसि पुष्णन्तुम इत्थं क्रौञ्चरिपो क्रौञ्च इति राक्षसस्य रिपुः यः कुमारः कार्तिकेयः अस्ति तस्य शिशुत्व विकला शिशुत्व कारणात् यत्र वैक्लव्यम् अस्ति सम्यक् रूपेण ज्ञानं तत्र नास्ति तानि श्रेयांसि पुण्यन्तु वः अर्थात युष्मान् श्रेयांसि पुण्यन्तु भवतां सर्वेषां कल्याणं करोतु इति इत्थम् अत्र किमस्ति किञ्चित् भिन्न भिन्नतया वक्तव्यमस्ति तर्हि असत् प्रलापः इति तर्हि तम् असत् प्रलापः इति व्युत्थ्यङ्गमस्ति अत्र उदाहरणद्वयं पुनः दत्तमस्ति त्यजामः हंस प्रयच्छ मे कान्तां गतिस्तस्यास्त्वया कृता विभावितैकदेशेन देयं यदपि युज्यते विक्रमोर्वशीये आगच्छति यदा उर्वशी लुप्ता जाता आसीत् लता रूपेण सा जाता आसीत् शाप कारणात् तदा विक्रमः यः अस्ति सः तस्याः अन्वेषणं करोति तदा कमपि हंसं दृष्ट्वा कथयति हंस प्रयच्छ मे कान्तां मे कान्तां हे हंस त्वं प्रयच्छ त्वमेव एतादृशः अस्ति यः मम प्रियां चोरितवती चोरितवसी चोरितवान् अस्ति यतोहि कथम् इदं प्रतीयते गतिस्तस्यास्त्वया हृता त्वया तस्याः गतिः हृता अस्ति यथा त्वं चलन गमनं करोसि तथा गमनं हंसवत् गमनम् एव मम प्रेयस्याः आसीत् अतएव प्रतीयते यत् त्वया एव एषा मम पत्नी प्रेयसी हृता अस्ति अतएव त्वं ददातु तर्हि इत्थम् असत्प्रलापः एव अस्ति अनेन प्रकारेण असत्प्रलापः अस्ति पुनः एकः अस्ति भुक्ता हि मया गिरया स्नातोऽहं वह्निना पिबामि यत् हरिहरि हरिहर हिरण्यगर्भा मत्पुत्रास्तेन नित्यानि इदं तु अद्भुतं वाक्यं भुक्ता हि मया गिरया मया कोऽपि कथयति यत् मया गिरयः सर्वे पर्वताः भुक्ताः पर्वतानां भोजनं कः करिष्यति स्नातोऽहं वह्निना वह्निना अहं स्नानं कृतवान् पिबामि यत् आकाशं मया पीतम् हरिहर हिरण्यगर्भा हरिहर हिरण्यगर्भ हरि विष्णु हर शिव हिरण्यगर्भ ब्रह्म हिरण्यगर्भ मत्पुत्रा एते त्रयोपि मम पुत्राः सन्ति अतेन नृत्यामि अतएव अहं नृत्यं करोमि तर्हि इत्थम् असत्प्रलापः एव अस्ति अस्तु तर्हि इत्थम् असत्प्रलापस्य एतानि उदाहरणानि अत्र दत्तानि सन्ति अग्रे व्याहारः इति अग्रिमं विध्यङ्गमस्ति व्याहारः अन्यार्थमेव व्याहारो हास्य लोभकरं वचः हास्य लोभकरं वचः हास्यं लोभोत्पादकं च वचः वाणी या वाणी अन्यार्थं प्रतिपादयति कथ्यते किञ्चिदपि
तस्य अर्थः किञ्चित् भिन्नः आगच्छति। इत्थं यः अस्ति सः व्याहारः। व्याहार इति विध्यङ्गम्। यथा मालविकाग्निमित्रे एव अस्ति, यथा मालविकाग्निमित्रे लास्य प्रयोगावसाने, लास्य प्रयोगावसाने अर्थात लास्यं भवति पार्वत्याः नृत्यम्, अर्थात मालविकायाः नृत्यं यदासीत् तत् नृत्यं लास्यम् आसीत्। तर्हि मालविका नृत्यं कृतवती, तदनन्तरं मालविका निर्गन्तुम् इच्छति, अधुना गन्तुकामा अस्ति, तदा विदूषकः कथयति। प्राकृत भाषायाम् अस्ति, परन्तु मा तावत् उपदेश शुद्धा गमिष्यसि, मया उपदेशेन शुद्धा भूत्वा न गच्छतु। किञ्चित् वदति। इत्युपक्तमे गणदासः कथयति यत् यः गणदासः अस्ति सः गुरुः अस्ति मालविकायाः। सः विदूषकं प्रति कथयति, आर्य उच्यतां यस्त्वया क्रमभेदो लक्षितः। किं मालविकायाः नृत्ये क्रमभङ्गः जातः आसीत् किम्? यदि एतादृशी स्थितिः अस्ति तदा भवान् कथयतु कुत्र क्रमभङ्गः जातः आसीत्। अधुना वयं दूरदर्शने सर्वदैव पश्यामः, सर्वदैव इत्थं चलति यत् नृत्य लैव् भवति, तत्र नर्तनं भवति, तत्र यत्र दोषः भवति तस्य दोषस्य ज्ञापनं तत्र क्रियते। तर्हि सः पृच्छति गणदासः यत् यदि भवतः शङ्का अस्ति यत् एषा किञ्चित् भिन्नं कृतवती अस्ति, नृत्यं सम्यक् रूपेण न कृतवती अस्ति, तर्हि भवान् कथयतु। तदा विदूषकः कथयति, सः तु हास्यप्रियः अस्ति। प्रथमं प्रत्यूषे ब्राह्मणस्य पूजा भवति, सा तया लङ्घिता। ऐसा सम्यक् रूपेण तो न कृतवती, यतोहि पूर्वं किमपि कार्यं भवेत् ततः पूर्वं ब्राह्मणस्य पूजा करणीया आसीत्। ऐसा तो मम पूजा तो कृतवती नहीं, अत एव तत्र एषः दोषः अस्ति। तर्हि इत्थं सः यत् कथयति तत्र हास्यमस्ति। किमपि वाक्यमस्ति तत्र किमपि अत्र योजयति, अर्थात् कश्चित् प्रसङ्गः भिन्नः, तत्र किञ्चित् अनेन प्रकारेण किञ्चित् भिन्नतया अत्र उक्तमस्ति, अत एव व्याहारः इति। इत्यादिना नायकस्य विश्रब्द नायिका दर्शन प्रयुक्तेन हास्य लोभकारिणा वचनेन व्याहारः। वस्तुतः स इच्छति यत् मालविका बहुकालपर्यन्तम् अत्र निवसेत्, यतोहि अग्निमित्रः यः अस्ति नायकः, तस्य मनसि आसीत् यत् एषा तु नृत्यं कृतवती, अधुना नृत्यानन्तरं सा गमिष्यति, अत एव अहं तु तां बहुकालपर्यन्तं न रक्ष्यामि। अत एव विदूषकः इत्थं कथयति यत् किञ्चित् कालपर्यन्तम् एषा विराजेत इति भवति। इत्थं व्याहारः। अधुना अन्तिमम् अस्ति मृदवम् इति। अन्तिमं विध्यङ्गं मृदवम्। दोषः गुणः, गुणः दोषः, यत्र स्युर्मृदवम् तत्। गुणाः दोषवत् प्रतीयन्ते, दोषाः गुणवत् प्रतीयन्ते। इत्थं यदा यत् वाक्यं भवति तत्र मृदवम् इति विध्यङ्गं भवति। अस्य
प्रसिद्धं उदाहरणम् अस्ति, प्रसिद्धः अतीव श्लोकः प्रसिद्धः अस्ति, यस्मिन् विषये एकस्मिन् दिवसे अस्माभिः विचारः अपि कृतः आसीत्। अभिज्ञानशाकुन्तले सः सारथी अस्ति, सः कथयति, नहीं, सेनापति अस्ति, सः कथयति व्यायामविषये, मेदश्छेदकृशोदरं लघुभवत् युद्धानि योग्यं वपुः सत्त्वानाम् उपलक्ष्यते विकृतिमच्चित्तं भयक्रोधयो उत्कर्षः स च धन्विनां जरिषवः सिद्ध्यन्ति लक्ष्ये चले मिथ्यैवभ्यसनं वदन्ति मृगयां दृग्विनोदः कृतः। अत्र मृगयायाः ये दोषाः सन्ति तान् दोषान् गुणरूपेण अत्र उल्लेखः अस्ति। अतएव अत्र किमस्ति, मृदवम् इति अस्ति। इदं श्लोकमपि त्यजामि, यतोहि सः अयमपि श्लोकः सर्वैः ज्ञायते। अतएव मृगयायाः ये दोषाः सन्ति तान् दोषान् गुणरूपेण अत्र वर्णनं ज्ञायते। अतएव अत्र मृदवम् इति विध्यङ्गम् अस्ति, यतोहि तत्र उक्तिवैचित्र्यं प्राप्यते। अस्तु, अनेन प्रकारेण त्रयोदश विध्यङ्गानां विवेचनं जातम्। अधुना विध्यङ्गानां विवेचनानन्तरं धनञ्जय अस्य प्रकरणस्य उपसंहारं कुर्वन् कथयति, एषामन्यतमेनार्थं पात्रं वाक्षिप्य सूत्रभृत् प्रस्तावनान्ते निर्गच्छेत् ततो वस्तु प्रपञ्चयेत्। एषाम् अन्यतमेनार्थम्, अन्यतमम् इति कः प्रत्ययः? तमप् इति महोदय। रिलेटिव डिग्री प्रत्यय। बहुषु मध्ये किमपि एकम्। अधुना बहवः विषयाः उक्ताः सन्ति, तत्र बहुषु मध्ये किमपि एकं स्वीकृत्य, अर्थात् कथोद्घात, प्रयोगातिशय, प्रवृत्तय, प्रवृत्तकम्, पुनश्च विध्यङ्गानि, इत्थम् एतानि बहूनि उक्तानि सन्ति, तेषु किमपि एकं स्वीकृत्य इति अन्यतमम्। येषाम् अन्यतमेनार्थं पात्रं वाक्षिप्य सूत्रभृत्, सूत्रभृत् अर्थात् सूत्रधारः पात्रम् आक्षिप्य पात्रेषु तस्य आक्षेपं कृत्वा प्रस्तावनान्ते, प्रस्तावनायाः अन्ते निर्गच्छेत् ततः वस्तु प्रपञ्चयेत्। सः सूत्रधारः किमपि एकम् अंगं स्वीकृत्य प्रस्तावनायाः अन्ते तस्य स्थापनां कृत्वा तदनन्तरं सः बहिः गच्छेत्, तदनन्तरं वस्तु प्रपञ्चयेत्। वस्तु प्रपञ्चयेत् अर्थात् नाटकस्य आरम्भं कुर्यात्, अर्थात् इत्थं प्रस्तावनानन्तरं नाटकस्य आरम्भः भवेत्। प्रस्तावनायां च सूत्रधारः किं कुर्यात्, एभिः किमपि एकं स्वीकृत्य, अर्थात् पूर्वं तु विध्यङ्गानां विवेचनात् पूर्वं कथोद्घातस्य उल्लेखः अभवत्, प्रयोगातिशयस्य उल्लेखः अभवत्, प्रवृत्तकस्यापि उल्लेखः अभवत्। तर्हि त्रयः एते विषयाः, पुनश्च त्रयोदश विध्यङ्गानि। तर्हि इत्थं षोडशसु किमपि एकं स्वीकृत्य प्रस्तावनायां तस्य
प्रयोगं कृत्वा तदनन्तरं प्रस्तावनायाः समापनं कृत्वा वस्तु प्रपञ्चे अर्थात नाटकस्य आरम्भं सः कुर्यात्। वस्तुतः सूत्रधारः एव तु भवति सर्वं करोति, अतएव सः सूत्रधारः नाटकस्य आरम्भं कुर्यात् इति। अनेन प्रकारेण अत्र विच्छेदानां विवेचनं जातमस्ति। परन्तु मया पूर्वमपि उक्तमासीत् यत् भरतः युद्धं न स्वीकरोति। भरतः त्रयोदश अङ्गानि आमुखाङ्गरूपेण न स्वीकरोति। परन्तु धनञ्जयेन उक्तमस्ति यत् वीथ्यङ्गानि यानि भवन्ति अर्थात् वीथि यस्य विवेचनम् अग्रे भविष्यति, रूपकेषु अन्यतमं रूपकं, तेषु त्रयोदश अङ्गानि भवन्ति। तानि त्रयोदश अङ्गानि आमुखाङ्गानि अपि भवितुमर्हन्ति। इत्थं एभिः अङ्गैः येषु अङ्गेषु मध्ये किमपि एकम् अङ्गं स्वीकृत्य तदा प्रस्तावनायाः समापनं भवेत्, अनन्तरं नाटकस्य आरम्भः भवेत्। भवतु नाम इत्थम् अस्य विवेचनं जातमस्ति। अधुना अग्रे किं नाम नाटकम् इति तस्य विवेचनं जातमस्ति, जायमानमस्ति। वस्तुतः तृतीय प्रकाशे 10 रूपकानां विवेचनम् अस्ति। स एव विषयः मुख्यः अस्ति, परन्तु ततः पूर्वं भूमिकारूपेण एते विषयाः स्थापिताः सन्ति। अस्तु, यदि कोऽपि प्रश्नः। एका वार्ता अन्या अस्ति यत् 31 जुलैतः अगस्त 7 पर्यन्तं संस्कृतसप्ताहः अस्ति। तर्हि अस्माभिः अपि संस्कृतसप्ताहस्य आयोजनं भवेत्। वस्तुतः सप्ताहस्य आयोजनं तु करणीयं भवति यत्र जनानामपि सहभागिता भवेत्। परन्तु अत्र कथं भविष्यति तस्मिन् विषये भवन्तः अपि विचारयन्तु। अस्माकम् एषः समयः तु निर्धारितः अस्ति 1 घण्टात्मकः। यदि भवन्तः विचारयिष्यन्ति तर्हि 7 दिनेषु 7 विषयान् स्वीकृत्य अहमेव किञ्चित् वदिष्यामि, अथवा अन्यः कोऽपि वदिष्यति। तत्र इत्थमपि कर्तुं शक्यते यत् यथा वेबिनार् भवति तथैव केचन अन्येपि योजिताः भविष्यन्ति, तेषामपि आध्यात्मिकं वक्तव्यादिकं भविष्यति। तर्हि एतस्मिन् विषये भवन्तः सर्वे विचारयन्तु। अधुना समयः अस्ति, यः विचारः भविष्यति न समयः तु नास्ति एव, तथापि अस्ति। श्वः एतस्मिन् विषये अस्माभिः विचारः करणीयः। यदि अधुना किमपि मनसि स्यात् तर्हि कथयन्तु। प्रणमामि सः। मम विचारो अस्ति यत् भवन्तः एव कोऽपि एतादृशः विषयः अस्ति यं सुकृति यथा कोऽपि भवतः यथा सङ्ग्रहः अस्ति, यथा काव्यगुणे उपरि काव्यलक्षणस्य उपरि वा यत् किमपि ये विषयाः सन्ति तस्योपरि भवेत्। यदि ते एक विषयोपरि सम्पूर्णरूपेण तस्य भवतः विचारः आगमिष्यति तर्हि वरं भविष्यति। वेबिनार् मध्ये किं भवति, ये बहिस्तात् योजिताः भवन्ति, बहु वेबिनारेषु दृष्टवान् अस्मि, ध्वनिः न आगच्छति, कृपया वदतु एकवारं, तस्मिन् समये प्रायः अर्धघण्टा गच्छति। अतः तत्र
अतः भवन्तः वयं सर्वे प्रायः 1 घण्टात्मक अस्मिन् समये प्रायः वयं सर्वे ये जनाः स्मः अत्र ते प्रायः सङ्गठितरूपेण अत्र स्मः। वेबिनार् मध्ये किं भवति, बहिस्तात् जनाः संयोजिता भवति, तर्हि तस्य ध्वनिः नागच्छति, इतः ध्वनिः न, तर्हि तत्र हच्पच् भवति, तत्र अस्तव्यस्त तत्र भवति। इदं तु भवति। तर्हि भवन्तः अत्र पाठयन्ति चेत्, अत्र बोधयन्ति चेत्, वयं सर्वे तत्र सम्यक् रूपेण पारिवारिकरूपेण अत्र शृणोमि, तत्र एतादृशी व्यवस्था तत्र न भवति। अत्र वर्गसदृशः एव भवति, अत्र किमपि काठिन्यमयं न अनुभवामः। न अनुभवामि। अतः भवन्तः एव कोऽपि विषयं तादृशविषयः भवेयुः यत् अधुना पर्यन्तं तस्य उपरि विमर्शः न जातः अस्ति। प्रतिदिनम् एकमेकं विषयं स्वीकृत्य तत्र अस्माकं बोधनं भवेत्। इदमेव भवितुम् भवतु, विचारयामः। एषः विचारः एकः मम विचारः अस्ति। पुनः यथा सर्वेषां सम्मतिः भविष्यति तथैव करिष्यामः। यतोहि अधुना पर्यन्तं संस्कृतभारतीजनाः मह्यं न उक्तवन्तः सन्ति यत् केन प्रकारेण किं भविष्यति। परह्यः सः पृथ्वीराजः आगतः अपि आसीत्, परन्तु सः पुनः पलायितः। तेन किञ्चित् नोक्तं यत्। नमो नमः। कथयतु। यह रमेश कुमार 7:30 एक क्या बोले मीटिंग रखा था उन्होंने, और मीटिंग में वो बताए कि क्या क्या कार्यक्रम रख रहे हैं वो लोग। संस्कृत सप्ताह मह्यं तु सः न उक्तवान्। तर्हि कथं भविष्यति, कः समयः, इत्थमेव तु भविष्यति, ऑनलाइन माध्यमेनैव भविष्यति। परन्तु कोऽपि उक्तवान् नहि, मह्यं न कोऽपि उक्तवान्। यतोहि अहं संस्कृतभारत्याः प्रान्ते तु अस्मि नहि, अहं तु क्षेत्राध्यक्षः अस्मि, तथापि अस्मिन् प्रान्ते तु निवसामि। झारखण्ड अस्ति श्रीमान्। केवलं झारखण्ड दायित्वं नास्ति, इतः परमपि दायित्वम् अस्ति, परन्तु झारखण्डः अपि तु अस्ति मम दायित्वे। ताराकान्त शुक्ला महोदय तु अस्ति। ताराकान्त शुक्ल महोदयः सः प्रान्ताध्यक्षः अस्ति। ह्यः बिहार प्रान्ते ह्यः सूचना आगतं यत् 4:00 5:00 एका गोष्ठी भविष्यति संस्कृतभारती पक्षतः। मम 4:00 योजनं जातं, तत्र बहु प्रयत्नं कृतवान्, परन्तु तथापि मम योजनं तत्र न सञ्जातः। अनन्तरं त्यक्तवान् अहम्। एषा स्थितिः भवति, एषा सर्वत्र स्थितिः भवति। अहं दीप्तांशुं कृतवान्, कथं कृतवान्, अहं बहु प्रयत्नं कृतवान्, परन्तु न जातम्। भवतु, पुनः या परंपरा चलति तथैव चलेत्, तथैव भवेत्। एकैकं विषयं स्वीकृत्य स्वकीयं मतं स्थापयिष्यामि। परन्तु तत्र अन्येषामपि यदि मतम् आगमिष्यति, अन्येषामपि यथा कोऽपि एतादृशः स्यात् यः किमपि लिखितवान् अस्ति, तस्य प्रस्तुतिं सः कुर्यात्, पुनः तस्मिन् विषये सर्वेषां समीक्षा भवेत्, पुनः अन्ते अहमपि वदिष्यामि। इत्थं यदि भविष्यति तर्हि अधिकम् उचितम् एवं भवितुमर्हति। अत एव यदि केचन किञ्चित् लिखितवन्तः सन्ति अथवा लिखिष्यन्ति, तेषां तदनन्तरं सर्वे स्वकीयं मतं स्थापयिष्यन्ति, अन्ते मदीयं मतं भविष्यति। तदपि भवितुमर्हति। कोऽपि एतादृशः अस्ति यः किमपि लिखितवान् अस्ति अथवा लिखिष्यति,
कस्मिन् दिवसे तु अहं वदिष्यामि यत् संस्कृत दिवसः किं संस्कृत सप्ताहस्य तर्हि सः विषयः कस्मिन् दिवसे भवेत् संस्कृत दिवसे भवेत् अगस्त मासस्य संस्कृत दिवस भवेत् भवतु अधुना पश्यामः अस्तु तदा शान्तिपाठः भवेत् आं महोदय श्रीमन्तः डॉक्टर सुनील कश्यप महोदय अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् हरि ओम् ॐ शान्तिः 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 भवतु नमो नमः महोदय नमो नमः नमो नमः नमो नमः